वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला याः कृते सर्वेषां सर्वासां च स्वागतं सुस्वागतं च व्याहरामि। इदं त्रयोदशपत्रं पाठ्यग्रन्थः लघुशब्देन्दुशेखरः कारकप्रकरणम्। अधुना आलोच्य विषय भवति द्वितीया उपपदविभक्तिः। पाठस्य मुख्यांशाः अन्तरावन्तरेण पदयोः अव्ययत्वं, युक्तग्रहणस्य प्रयोजनं, कालशब्दस्यार्थः, वार्तिकानाम् उदाहरणानि, कर्म प्रवचनीय युक्ते द्वितीया इति सूत्रस्य अर्थः। आदौ उपक्रमः। पाणिनीय व्याकरणे उपपद विभक्त्यर्थं कानिचित् सूत्राणि पाणिनिना प्रणीतानि, परन्तु उपपद विभक्तेः साक्षात् कश्चन प्रयोगः अष्टाध्याय्यां न दृश्यते, परन्तु महाभाष्यकारेण सह युक्ते अप्रधाने इति सूत्रभाष्ये उपपद विभक्तेः विचारो विहितः। एवं च उपपद विभक्तेः कारक विभक्ति बलीयसी इति परिभाषा पतंजलिना स्वीकृता। सहयुक्ते अप्रधाने इति सूत्रे अप्रधान ग्रहणं मास्तु इति भाष्यकारस्य आशय भवति। यदि अप्रधान ग्रहणं न स्यात् तर्हि सहयोगे कुत्र तृतीया इति प्रश्नः आगच्छति। तर्हि सहयोगे उभयत्र तृतीया स्यात्, यथा पुत्रेण सहागतः पिता इति वाक्ये सहयोगे पुत्र इत्यत्र तृतीया भवति, तथैव पितुः इत्यत्रापि तृतीया स्यात् इति आशंक्य महाभाष्यकारेण उक्तं यत् पितुः इत्यत्र तृतीया नैव भविष्यति, यतोहि प्रथमा विभक्ति भवति कारक विभक्ति। एवं च सहयोगे या तृतीया विभक्ति भवति सा तृतीया तु उपपद विभक्ति। अतएव उपपद विभक्तेः कारक विभक्तिः बलीयसी इति परिभाषया प्रथमा विभक्ति एव स्यात् न तु तृतीया विभक्ति। एवं प्रकारेण सहयुक्ते अप्रधाने इति सूत्रे पतंजलिना उपपद विभक्तेः विचारः कृतः। पाणिनीय व्याकरणे उपपद विभक्ति निमित्तं काचित् संज्ञा नोपनिबद्धा। यथा पाणिनीय व्याकरणे कारक संज्ञा भवति, समास संज्ञा भवति, कर्म प्रवचनीय संज्ञा भवति, तथैव उपपद विभक्ति संज्ञा नास्ति। या विभक्तिः किंचित् पदम् आश्रित्य उत्पद्यते सा उपपद विभक्तिः। पदांतर योग निमित्तिका विभक्तिः उपपद विभक्तिः इति बालमनोरमा टीकायां लिखितम् अस्ति। अथवा पद निमित्तिका या विभक्तिः सा उपपद विभक्तिः। स्पीजर महोदयानां मते they are allowed to make us a compound with their noun, then the noun is the former number. उपपद विभक्तेः संबंध रूप अर्थः कल्पितः शास्त्रकारैः। संबंध उपपद विभक्तिनां
शेषषष्ट्याश्च अर्थः। उपपद विभक्त्या संबंध सामान्यम अवगम्यते इति लक्ष्मी टीकाकारः प्रतिपादयति। सर्वेपि वैयाकरणाः तत्र उपपद विभक्तेः संबंधत्वं परिकल्पयन्ति। एवं च संबंधे षष्ठी विभक्तिः स्यात्। एवं च उपपद विभक्तेः अर्थः भवति संबंधः एवं च शेषषष्ट्या अर्थः। उपपदस्य संसर्गघटकत्वेन तात्पर्यग्राहकत्वात् च उपपद विभक्तित्वम् इति भाटतन्त्ररहस्ये खण्डदेवेन उक्तम् अस्ति। अनेन अस्याः संबंधरूपार्थः प्रतिपादितः। द्वितीया उपपद विभक्ति निमित्तं सूत्रत्रयं प्रणीतं पाणिनिना वार्तिककारेण कात्यायनेन वार्तिकद्वयम् उपन्यस्तम्। अतएव अद्य त्रीणि सूत्राणि आश्रित्य वार्तिकद्वयं च आश्रित्य चर्चा करिष्यते। आदौ अंतरा अंतरेण युक्ते इति सूत्र विषये चर्चा करिष्यते। अंतरावंतरेण युक्ते इति सूत्रं विधिसूत्रं भवति। अंतरावंतरेण पदाभ्यां योगे द्वितीया विभक्तिः विधीयते। अस्य सूत्रस्य अर्थः एवं करणीयः। अंतराश्च अंतरेणश्च तयोः इतरेतरयोगद्वन्द्व समासे अंतरावंतरेणौ ताभ्यां युक्तम् अंतरावंतरणे युक्तम् तस्मिन् अंतरावंतरेण युक्ते। अत्र कः समासः? तृतीया तत्पुरुष समासः। कर्मणि द्वितीया इति सूत्रात् द्वितीया इति पदम् अनुवर्तते। तथा च आभ्यां योगे अंतरावंतरेण इति पदाभ्यां योगे द्वितीया स्यात् इति सूत्रार्थः प्रतिपादितः दीक्षितेन। अंतरा शब्दस्य योगे संबंधार्थे प्राप्ता षष्ठी अनेन सूत्रेण बाध्यते। इतः पूर्वं मया उक्तं यत् उपपद विभक्तेः संबंधरूपः अर्थः कल्पितः शास्त्रकारैः। अतएव संबंधार्थे शेषे षष्ठी इति सूत्रेण षष्ठी प्राप्नोति। एवं च प्राप्तां षष्ठीं अंतरावंतरेण युक्ते इति सूत्रं बाधते। अतः षष्ठी विभक्तेः अपवादभूता इयं द्वितीया विभक्ति। अंतरावंतरेण शब्दौ मध्यार्थकौ स्तः। अर्थात अंतरा शब्दस्य अर्थः भवति मध्य। अंतरा अंतरेण इति पदद्वयम् अस्ति। उभयोः पदयोः अर्थः मध्यः इति। किन्तु कुत्रचित् अंतरेण शब्दस्य विनापि अर्थः परिकल्पितः। अत्र सूत्रे पदद्वयम् अस्ति। अंतरा इति एकं पदम्, अंतरेण इति अपरं पदम्। अनयोः पदयोः अव्ययत्वं संसाधितं नागेशेन। अंतरापदं तावन्तं
अर्थात स्त्रीलिंगांतम टप प्रत्ययांतम अंतरापदम, अंतरेण पदम तृतीयांतम इति प्रतीयते, परंतु प्रकृतस्थले नाम अत्र सूत्रे अंतरापदम अंतरेण पदम च अव्ययसंज्ञकं भवति। अंतरेण पदम अटावंतम, अर्थात अंतरा इत्यत्र अजाद्यतष्टापिति सूत्रेण टप प्रत्यय भवति, एवं च आकारान्तं स्त्रीलिंगान्तं पदम, किंतु अंतरेण पदम न टावंतम, ततः तत्साहचर्यात् अंतरापदम अपि अटावंतम, यतोहि अंतरेण पदम अटावंतम तत्सहोच्चारितत्वात् अंतरापदम अपि अटावंतम अस्त्रीलिंगान्तं पदम इति कल्पनीयम्। अटावंतम अंतरापदम अव्ययम्, अतः अंतरापद साहचर्यात् अंतरेण पदमपि अव्यय संज्ञकम्। इत्थम् अनयोः पदयोः अंतरावंतरेण पदयोः अव्ययत्वं प्रतिपादितम्। साहचर्यं कथं भवति? अस्माभिः उच्यते तत् साहचर्यात् अंतरापदम अटावंतम, अटावंत अंतरापद साहचर्यात् अंतरेण पदम अव्ययसंज्ञकम् इति। साहचर्यं भवति सादृश्यं, तद् यथा अस्य गोः द्वितीयेन अर्थः इति गौरेव आनीयते, न तु अश्वस्य आनयनं भवति न वा गदर्भस्य आनयनम्। अतएव दृष्टान्तपरभाष्येण सदृशानामेव प्रयोगे सहायते इत्यर्थस्य प्रतिपादनं दृश्यते। यथा अस्य गोः द्वितीयः सहयोगी आवश्यकः इति अर्थके गोः द्वितीयेन अर्थः इति वाक्य उपदेशे अपरः गौरेव गृह्यते, न तु अश्वस्य ग्रहणं भवति अथवा गधर्वस्य ग्रहणं भवति। सूतस्य उदाहरणं भवति, अंतरापदस्य उदाहरणम् अंतरा त्वां मां हरिः इति। तब मम मध्ये साक्षिरूपः श्रीहरिरेव इति अस्य निष्कर्षः। अत्र वाक्ये त्वद् अवधिकः मतवधिकः यो मध्यभागः तत्र हरेः वृत्तिता इति अर्थ। मध्यार्थकस्य अंतरापदस्य योगे अंतरावंतरेण युक्ते इति सूत्रेण अस्मद् शब्दात् जुष्मद् शब्दात् च द्वितीया विभक्तिः विधीयते, तथा च मां त्वाम् इति रूपं निष्पन्नम्। अत्र शेषे षष्ठी इति सूत्रेण षष्ठी विभक्तिः प्राप्ता आसीत्, किन्तु अंतरावंतरेण युक्ते इति सूत्रकरणेन षष्ठी विभक्तिं प्रबाद्य द्वितीया विभक्तिः विहिता। अतएव अंतरा त्वां मां हरिः इति वाक्यं साधु। अंतरेण पदस्य उदाहरणं भवति अंतरेण हरिं न सुखम्, हरिसाक्षात्कारं विना जनानां सुखं नास्ति इति वाक्यार्थः। अत्र अंतरेण शब्दस्य योगे हरिशब्दात्
द्वितीया विधीयते। अंतरा अंतरेण युक्ते इति सूत्रे युक्त ग्रहणस्य किं प्रयोजनम् इत्यस्मिन् विषये चर्चा क्रियते। सूत्रे युक्त ग्रहणात् अंतरा त्वां मां वा कृष्णस्य मूर्तिः इत्यत्र कृष्ण शब्दार्थेन सह अंतरा पदार्थस्य अन्वयाभावात् कृष्ण पदात् द्वितीया न भवति। यदि द्वितीया न स्यात् तर्हि का विभक्ति स्यात्? संबंधे षष्ठी विभक्ति शेषे षष्ठी इति सूत्रेण। अतएव कृष्णस्य इत्यत्र षष्ठी विभक्ति विहिता न तो द्वितीया विभक्ति। यदि उक्त ग्रहणं न स्यात् सूत्रे तर्हि कृष्णस्य इत्यत्रापि द्वितीया स्यात्। एतदेव सूत्रे युक्त ग्रहणस्य प्रयोजनम्। अत्र विषये नागेशस्य मतं विविच्यते। अंतरा पदार्थेन साकं हरिपदार्थस्य योगे अंतरावंतरेण युक्ते इति सूत्रेण हरिशब्दात् द्वितीया प्राप्ता। हरिपदार्थस्य अस्ति क्रियया साकम् अन्वये हरिशब्दात् प्रथमा प्राप्ता। प्रथमा भवति कारक विभक्ति। इतः पूर्वं मया उक्तं महाभाष्यकारेण प्रथमा विभक्तेः कारक विभक्तित्वेन व्यवहारः कृतः। अनेन सूत्रेण विहिता द्वितीया उपपद विभक्तिः। अतः उपपद विभक्तेः कारक विभक्तिः बलीयसी इति परिभाषया प्रथमा विभक्तेः बलवत्वात् हरिशब्दात् प्रथमा भवति। किम अन्वयोः अंतरेण ज्ञानेन इत्यत्र षष्ठी प्रयोगे किम नियामकम् इति प्रश्नः आगच्छति। यदि अंतरावंतरेण युक्ते इति सूत्रेण द्वितीया विभक्तिः स्यात् तर्हि किम अन्वयोः अंतरेण इत्यत्र कथं न द्वितीया? अन्वयोः इति षष्ट्यन्त प्रयोगः भवति। अंतरेण शब्द योगे अत्रापि कथं न द्वितीया विभक्तिः इति शंका। अत्र किम नियामकम् इति जिज्ञासायां नागेशेन समाहितं यत् यत्र अवधित्वरूपं नियामकम् यत्र द्वयोः मध्ये मध्यत्व निमित्तस्य अवधित्वस्य ज्ञानं भवति तत्रैव द्वितीया। तस्य संबंधत्वेन बोधे षष्ठी इति एकं समाधानम्। अपरं समाधानं भवति प्रथमैकवचनान्तस्य अंतरापदस्य प्रयोगः न कुत्रापि समुपलब्धः। अप्रथमान्तम् अंतरापदं सर्वदा अव्ययसंज्ञकम्। अतः अंतरापद साहचर्यात् अंतरेण पदमपि अव्ययसंज्ञकम्। अंतरा शब्दोऽयम् अदृष्टापचारः इति भाष्यमेव प्रमाणम्। तदनन्तरं द्वितीयं सूत्रं भवति कालाध्वनरत्यन्त संयोगे। विधिसूत्रमिदम् अनेन सूत्रेण द्वितीया विभक्तिः विधीयते। इयं द्वितीया उपपद विभक्तिः भवति। पदनिमित्तिका विभक्तिः उपपद विभक्तिः। अधुना
सूत्रार्थः विविच्यते। कालश्च अध्वा च इति विग्रहे इतरेतर योग द्वंद्व समासे कालाध्वनौ इति। तयोः कालाध्वनोः अंतः विच्छेदः तम अतिक्रांतः अत्यंतः अत्यंतः चासौ संयोगः अत्यंत संयोगः तस्मिन् अत्यंत संयोगे तत्पुरुष गर्भक कर्मधारयो वयम्। कालाध्वनः षष्ठी द्विवचनान्तं पदम् अत्यंत संयोगे सप्तम्यन्तं पदम् कर्मणि द्वितीया इति सूत्रात् द्वितीया इति पदम् अनुवर्तते। तथा च अत्यंत संयोग गम्यमाने कालवाचकात् मार्गवाचकात् च शब्दात् द्वितीया स्यात् इति सूत्रार्थः लब्धः। अध्वा शब्दस्य अर्थः भवति मार्गः। अत्यंत संयोगः नाम निरंतर सन्निकर्षः निरंतर संबंधः इत्यर्थ। निरंतर संयोगः केन इति आकांक्षा उदेति। अनया आकांक्षया सच निरंतर संबंधः गुण क्रिया द्रव्यैः अभावेन च इति नागेशेन समाहितम्। नागेशेन अभावेन इत्यपि उक्तम्। तेन माशं भोजनाभावः इति प्रयोगः सिद्ध्यति। कालाध्वनरत्यंत संयोगे इति सूत्रे काल शब्दः उच्चारितः। तस्य काल शब्दस्य कः अर्थः इति विचारः उपस्थाप्यते। काल शब्दः अनेकार्थः कलयति नाशयति आयुः इति कालः। कालस्य परमेश्वर स्वरूपत्वम् अपि स्वीकृतम्। कालस्य द्रव्यत्वम् अंगीकृतं कुमारीलभट्टे। भर्तृहरिमते कालो भवति ब्रह्मणः स्वातंत्र्य शक्तिः। येन मूर्तेन उपश्चय अपश्चयश्च लक्ष्यते तं कालम् आहु इति पतंजलिना उक्तम्। वैशेषिकाणां मते कालस्य द्रव्यत्वं विभुत्वं नित्यत्वं एकत्वं च किन्तु सच कालो न प्रत्यक्षः किन्तु अनुमान साध्यः। अस्य सूत्रस्य उदाहरणं प्रस्तूयते। आदौ कालस्य उदाहरणं। कालस्य उदाहरणं भवति मासं कल्याणि। मासपर्यन्तं निरन्तरं सुखम् इत्यर्थः। अत्र दुःखस्य अत्यन्ताभावः अवगम्यते। कालवाची मास शब्दः। कालवाचकस्य मास शब्दस्य गुणवाचकेन कल्याणीवाचकेन शब्देन साकम् अत्यंत संयोग विद्यते। अतः कालाध्वन्वः अत्यंत संयोगे इति सूत्रेण कालवाचकस्य मास शब्दस्य द्वितीया। अत्र कालवाचकेन साकं गुणवाचकस्य शब्दस्य अत्यंत संयोगे इदम् उदाहरणम्। मासम् अधीते इति द्वितीयम् उदाहरणम्। विरामं न कृत्वा अध्ययनं करोति इति अर्थः। कालवाची मास शब्दः
अधीते क्रियया साकं कालवाचकस्य मासस्य अत्यंत संयोग। अतः अनेन सूत्रेण द्वितीय तेन मासम अधीते इति वाक्यम उपपन्नम। क्रियाकालयोः अत्यंत संयोगस्य उदाहरणम इदम। मासम गुडधानाः पक्वाः यवाः धानाः इति उच्यते। गुडेन मिश्रिताः धानाः गुडधानाः तृतीया तत्पुरुष। मास पर्यंत विराम भोजनार्थम गुड़ मिश्रित धानानां प्राप्ति इत्यर्थः। कालवाची मास शब्द, द्रव्यवाची गुड़धान शब्द। अनयोः अत्यंत संयोगे कालवाचकात् मास शब्दात् द्वितीया। इदम उदाहरणं भवति द्रव्यकालयोः अत्यंत संयोगस्य। तदनन्तरम् अध्वोनः उदाहरणम्। क्रोशं कुटिला नदी, क्रोशं यावत् बक्रा नदी इत्यर्थः। मार्गवाची क्रोश शब्दः, गुणवाची कुटिल शब्दः। अनयोः निरन्तरत्वात् क्रोश शब्दात् अनेन सूत्रेण द्वितीया। गुणोऽध्वोनोः अत्यंत संयोगस्य इदम् उदाहरणम्। द्वितीयम् उदाहरणं भवति क्रोशम् अधीते। क्रोशरूपे मार्गे गच्छन् सन् अविरामं पठति इत्यर्थः। मार्गवाची क्रोश शब्दः, अधीते क्रियापदम्। अनयोः अत्यंत संयोगत्वात् मार्गवाचकात् क्रोश शब्दात् अनेन सूत्रेण द्वितीया विधीयते। इदम् उदाहरणं कस्य? क्रियाध्वनोः अत्यंत संयोगस्य। तृतीयम् उदाहरणं क्रोशं गिरिः। गिरिः नाम पर्वतः। विद्यते क्रियायाः अध्याहारः करणीयः। मार्गवाची क्रोश शब्दः, द्रव्यवाची गिरि शब्दः। अनयोः अत्यंत संयोगत्वात् मार्गवाचकात् क्रोश शब्दात् द्वितीया विधीयते। द्रव्याध्वनोः अत्यंत संयोगस्य उदाहरणमिदम्। अत्र षट् उदाहरणानि प्रदर्शितानि। तत्र मार्गवाचकस्य कृते त्रीणि, कालवाचकस्य कृते त्रीणि उदाहरणानि। सूत्रे अत्यंत संयोग पद उपादानस्य प्रयोजनं विविच्यते। सूत्रे यदि अत्यंत संयोग पदम नोपपादीयते तदा मासस्य द्विरधीते इति वाक्ये मास शब्दात् द्वितीयापत्तिः स्यात्। अत्र द्विः इति सुच प्रत्ययान्तम् अव्ययम् अध्ययन क्रियागत द्वित्व संख्यां बोधयति द्विपदम्। अत्र निरंतर संबंधो नास्ति। अतः कालाध्वनरत्यंत संयोगे इति सूत्रेण द्वितीया न भवति। यदि द्वितीया विभक्ति न स्यात् तर्हि का विभक्ति? न संबंधे शेषे षष्ठी इति सूत्रेण षष्ठी विभक्ति विधीयते। एवं च क्रोशस्य एकदेशे पर्वतः इत्यत्र निरंतर सन्निकर्षाभावात् द्वितीया न भवति। अधुना पुनरपि एकः प्रश्नः आगच्छति।
एकादश्यां रात्रौ जागृयात् इति वाक्ये कथं द्वितीया न स्यात् इति प्रश्नः आगच्छति। अत्र कालवाचकः रात्रिशब्दः जागृयात् इति क्रियापदम् अनयोः अत्यंत संयोगत्वात् कालाध्वनोरत्यंत संयोगे इति सूत्रेण कालवाचकात् रात्रिशब्दात् द्वितीया प्राप्नोति। तर्हि कथं द्वितीया न स्यात् इति प्रश्नः। परन्तु अत्यंत संयोग सत्त्वेपि विवख्यातः कारकाणि भवन्ति इति नियमेन अत्र कर्मत्वेन अविवख्या कृता। एवं च अधिकरणत्वेन विवक्षिते सप्तम्यधिकरणे इति सूत्रेण अत्र सप्तमी विहिता। अतएव एकादश्यां रात्रौ जागृयात् इति वाक्यं। तत् तृतीयं सूत्रं भवति कर्म प्रवचनीय युक्ते द्वितीया। इदं विधि सूत्रम् अनेन सूत्रेण द्वितीया विभक्तिः विधीयते। इयं द्वितीया उपपद विभक्तिः भवति। क्रियाम् आश्रित्य तस्याः विधानाभावात् सा उपपद विभक्तिः। कर्म प्रवचनीयेन युक्तं कर्म प्रवचनीय युक्तं तस्मिन् कर्म प्रवचनीय युक्ते तृतीया तत्पुरुष समासः। कर्म प्रवचनीय संज्ञकस्य शब्दस्य योगे द्वितीया विभक्ति भवति। किंतु सर्वत्र न कर्म प्रवचनीय संज्ञकस्य शब्दस्य योगे द्वितीया। तत्र अष्टाध्याय्यां कर्म प्रवचनीय संज्ञा विधानार्थं 15 सूत्राणि पाणिनिना विरचितानि। तत्र 10 सूत्रैः विहिता या कर्म प्रवचनीय संज्ञा तत्रैव द्वितीया विभक्ति। यथा अनुर्लक्षणे हीने तृतीये उपोधिके च अभिरभागे लक्षण हितं भूताख्यान विप्सा भाग प्रतिपर्जनवः अपि पदार्थ संभावना अन्वसर्ग गरः समुच्चयेषु इत्यादिषु 10 सूत्रेषु यत्र कर्म प्रवचनीय संज्ञा विधीयते तत्र कर्म प्रवचनीय शब्दस्य योगे द्वितीया विभक्ति। अन्यत्र द्वितीया विभक्ति न भवति। एतादृशानि त्रीणि सूत्राणि सन्ति। यथा आंग मर्यादावचने अपपरिवर्जने प्रतिः प्रतिनिधि अस्मात् एतैः त्रीणि सूत्रे यत्र कर्म प्रवचनीय संज्ञा विधीयते तत्र पंचमी विभक्ति भवति। एवं च अधीरेश्वरे विभाषाकृञ् इति सूत्रद्वयेन यत्र कर्म प्रवचनीय संज्ञा विधीयते तत्र तु सप्तमी विभक्ति भवतु नाम। अत्र सूत्रे युक्त ग्रहण सामर्थ्यात् कर्म प्रत्यय संबंध प्रतियोगी वाचकात् शब्दात् द्वितीया विधीयते। उदाहरणं यथा जपम अनुप्रावर्षत इत्यत्र अनुशब्दस्य लक्षणे
प्रवचनीयत्वेन जपशब्दात् द्वितीया विभक्ति। पूर्व पाठे कर्म प्रवचनीय संज्ञा विषये मया विस्तृता चर्चा विहिता। सर्वाणि अपि उदाहरणानि विचारितानि, अतः अत्र पुनः विचारो न क्रियते। इत्थं त्रीणि सूत्राणि व्याख्यातानि। अधुना वार्तिकद्वयम् उपस्थाप्यते। द्वितीया उपपद विभक्ति निमित्तं वार्तिकद्वयं कात्यायनेन प्रणीतम्। प्रथमं वार्तिकं भवति उभसर्वो तसोक्कार्या दिगुपर्यादिषु त्रिषु द्वितीया अमृडितान्तेषु ततो अन्यत्रापि दृश्यते। इदं श्लोकवार्तिकं कर्मणि द्वितीया इति सूत्रे भाष्ये पठितं। सिद्धान्तकौमुद्यां तु उपान्वध्वां वश इति सूत्रे उपन्यस्तम्। उपपद विभक्तिम् आह वार्तिककारः। उभयतः इत्यादि पदानां योगे द्वितीया विभक्ति विधानार्थम् इदं वार्तिकं पठितं कात्यायनेन। उपपद विभक्तीनां संबंधो अर्थः षष्ठी अपवादत्वात् द्वितीया। श्लोक वार्तिकस्य अर्थः उपस्थाप्यते। उभश्च सर्वश्च तयोः तसौ तदन्त योगे द्वितीया भवति। प्रकृतिः द्विवचने वर्तते, अतः तसोरिति द्विवचने निर्देशः, अर्थात् तस् प्रत्ययान्तः यः उभशब्दः सर्वशब्दश्च यथा उभयतः सर्वतः इति तयोः योगे द्वितीया। धिक् नाम निंदा, धिक् योगे द्वितीया। उपर्यादिषु त्रिषु नाम उपरि अधि अधः इति त्रिषु शब्देषु इति। उपरि अधि अधः शब्दानां दिरुक्तानां योगे द्वितीया। ततः अन्यत्रापि द्वितीया भवति, अर्थात शिष्टे ही यस्मिन् प्रयोगे द्वितीया प्रयुक्ता, किंतु तत्र द्वितीया विभक्ति विधायकं किमपि विशेष वचनं तत्र नास्ति, तत्रैव अनेन द्वितीया भवति इति वार्तिकार्थः। वार्तिकस्य उदाहरणम् आदौ उभयतः इत्यस्य उदाहरणम्। उभयतः कृष्णं गोपा। कृष्णस्य उभयोः पार्श्वे गोपाः तिष्ठन्ति इति अर्थः। अत्र षष्ठी अर्थे द्वितीया विधीयते। उभसर्वयोः गणे परस्पर सादृश्यात् तसिल प्रत्ययान्तः एव ग्राह्यः, न तु तसि प्रत्ययान्तः। अत्र उभयतः शब्द योगे कृष्ण शब्दात् द्वितीया भवति। अत्र उभांसे उभय शब्द निष्ठम प्रकृतित्वम् उभ शब्दे आरोप्यते। सर्वतः इत्यस्य उदाहरणं सर्वतः कृष्णं। भक्तत्वेन सर्वतः कृष्णं गोपाः सन्ति। सर्वतः पदयोगे कृष्ण शब्दात् द्वितीया। धिक् इत्यस्य उदाहरणं धिक् कृष्णा भक्तं। कृष्णस्य यः भक्तिरहितः तत्संबन्धिनी निंदा इत्यर्थः। धिङ्मूर्खः इत्यत्र संबोधने तु प्रथमैव, यतोहि संबोधन पदार्थस्य क्रियानयित्वात् कारक विभक्ति अस्ति। धिक् योगे द्वितीया तु उपपद विभक्ति। अतः उपपद विभक्तेः कारक विभक्ति बलीयसी इति परिभाषया संबोधने प्रथमा भवति। उपरि इत्यस्य उदाहरणम् उपरि उपरि लोकं हरेः। उपरि पदं सामीप्य रूपार्थं, तस्य द्वित्वं, तस्य
परमामृडितम इति द्विरुक्त उत्तरभागस्य आमृडित संज्ञा भवति। लोकम इति षष्ट्यर्थे अनेन वार्तिकेन द्वितीया। अधीत्य इत्यस्य उदाहरणम् अध्यधिलोकम् ऊर्ध्वदेश रूप अर्थो अधिशब्दः उपरि अधसः सामीप्य इति अधिशब्दस्य द्वित्वम् अत्र लोकशब्दात् अनेन वार्तिकेन द्वितीया। अधशब्दस्य उदाहरणम् अधो अधलोकम् अधोदेश वृत्तित्वम् अधोदेशः अत्रापि लोकशब्दात् द्वितीया। द्वितीयं वार्तिकं भवति अभितः परितः समया निकषाः प्रतियोगेपि। अभितः परितः समया निकषाः प्रति इति एतेषां पदानां योगे द्वितीया विभक्ति विधीयते इति वार्तिकार्थ। वार्तिकमिदं पूर्वस्मिन् वार्तिके पठितस्य ततो अन्यत्रापि दृश्यते इति वचनस्य व्याख्यानभूतम्। अभितः परितः इत्यत्र परि अभिभ्याम् इति तसिल प्रत्यय समया निकषा शब्दौ सामीप्यवचनौ अव्ययौ। हा इति खेदार्थकः प्रतीति क्रिया विशेषणार्थकत्वेन उपसर्ग संज्ञको भवति न तु कर्म प्रवचनीयः। वार्तिकस्य उदाहरणानि अभितः इत्यस्य उदाहरणं भवति अभितः कृष्णम् अभितः योगे कृष्ण शब्दात् द्वितीया विभक्ति विधीयते। परितः इत्यस्य उदाहरणं परितः कृष्णम् अत्र परितः शब्द योगे कृष्ण पदात् द्वितीया विधीयते। समया इत्यस्य उदाहरणं ग्रामं समया अर्थात ग्राम समीपे इत्यर्थः। ग्रामपदे अत्र द्वितीया विभक्ति भवति। निकषा इत्यस्य उदाहरणं निकषा लङ्कां लङ्कायाः समीपम् इति अर्थः। अत्र निकषा पद योगे लङ्काम् इत्यत्र द्वितीया विभक्ति विधीयते। हा इत्यस्य उदाहरणं हा कृष्णा भक्तं यो हि कृष्ण भक्ति बहिर्मुखः तस्य निंदा गम्यते नास्तिकत्वात्। अत्र हा शब्दस्य योगे कृष्णा भक्तम् इत्यत्र द्वितीया विभक्ति। प्रति इत्यस्य उदाहरणं बुभुक्षितं न प्रतिभाति किंचित् बुभुक्षितस्य यनस्य कर्तव्य विषयकं किमपि ज्ञानं नास्ति इति अर्थः। अत्रापि प्रतिशब्द योगे बुभुक्षितम् इत्यत्र द्वितीया विभक्ति। तत्र वैकल्पिक द्वितीया उपपद विभक्ति विधानाय कानिचित् सूत्राणि अपि पाणिनिना प्रणीतानि। तत्र नित्यतया उपपद विभक्तौ द्वितीया भवति यथा अंतरावंतरेण उक्ते कालाध्वनरत्यंत संयोगे कर्म प्रवचनीय युक्ते इत्यादीनि सूत्राणि पाणिनिना प्रणीतानि। तथैव उपपद द्वितीया विभक्तौ विकल्पतया रूपसाधनाय कानिचित् सूत्राणि पाणिनिना विरचितानि यथा एनपा द्वितीया। अत्र विकल्पेन षष्ठी भवति द्वितीयापि भवति। पृथग विना नानाभिः तृतीया अन्यतरस्याम् इत्यादीनि सूत्राणि सन्ति किन्तु यथास्थलं चर्चा करिष्यते। इत्थं द्वितीया उपपद विभक्ति विषये व्याख्यानम् उपस्थापितम्। अधुना पाठस्य सारः
उपस्थाप्यते। अंतरावंतरेण युक्ते इति विधिसूत्रम् अनेन द्वितीया विभक्ति विधीयते। अंतरावंतरेण इति पदद्वयम् अव्ययसंज्ञकम् सूत्रे युक्तग्रहणं स्पष्टार्थम् इति नागेशस्य मतम्। षष्ठी विभक्तेः अपवादभूता द्वितीया उपपद विभक्ति अंतरांतरेण शब्दौ मध्यार्थकौ कालाध्वनरत्यंत संयोगे इति विधिसूत्रम् अनेन द्वितीया विभक्ति विधीयते। गुण क्रिया द्रव्यैः अभावेन च अत्यंत संयोगः स्वीकरणीयः। सूत्रे अत्यंत संयोगाभावे मासस्य द्विरधिते इत्यत्र द्वितीया विभक्ति स्यात्। कर्म प्रवचनीय युक्ते द्वितीया इति विधिसूत्रम् अनेन द्वितीया विधीयते। क्रियाम् आश्रित्य तस्याः द्वितीयायाः विधानाभावात् सा उपपद विभक्ति। उपपद विभक्तीनां संबंधोऽर्थः षष्ठी अपवादत्वात् द्वितीया। धिग्योगे द्वितीया विभक्तिर्भवति परंतु धिङ् मूर्ख इति संबोधने प्रथमा इति सम्।